हरि ओम्, किं स्वीकर्तुम् इच्छन्ति? ओहो, प्रथमं वदतु अत्र किं किं लभ्यते इति। अस्तु, मसाला दोसा, केसरीबात्, काराबात्, रोटी चट्नी, उत्तपा, कारपोङ्गल्, इड्ली हे साम्बार्। हे तिष्ठतु तिष्ठतु, किञ्चित् सावधानेन वदतु, एकैकं वदतु, वयं विचिन्त्य सूचयामः। अस्तु, रुचिकरं मसाला दोसा वर्तते, स्वीकुर्वन्ति वा? मसाल दोसा, तस्मिन् नवनीतं भवति, मेदोवर्धकम् अस्ति। अन्यत् किमस्ति? तर्हि पूरी सागु? पूरी तैलेन भर्जितं खाद्यं, तैलमयमेव भवति। नाना भगिनी, पूरी तु मास्तु एव। अन्यत् किमस्ति? तर्हि उत्तमघृतेन निर्मितं केसरीबात् वर्तते, आनयामि वा? घृतेन कृतं मधुरं वा? नो वे, अहं स्थूला भविष्यामि। अन्यत् किमस्ति? अस्माकम् उपहारगृहे खारपोङ्गल् प्रसिद्धम् अस्ति, बहु रुचिकरं भवति, आनयामि वा? कटु खादनेन बीपी वर्धते। अन्यत् किमस्ति? हे देवा, प्रातरेव कीदृशः ग्राहकाः आगताः, वराकाः। अस्तु, साधारणं स्वादिष्टं च इड्ली साम्बार् वर्तते, आनयामि वा? इड्ली मध्ये माषदालः भवति, ग्यास्ट्रिक् जायते, अतः मास्तु। अत्र वेजिटेबल् सलाड् लभ्यते वा? वेजिटेबल् सलाड् इति वक्तुम् एतावान् समयः अपेक्षितः वा? अवश्यं लभ्यते। भवन्तः अपि एतदेव स्वीकुर्वन्ति खलु? चिन्ता नास्ति वा? नैव, अस्माकं तु वेजिटेबल् सलाड् मास्तु एव। वयं तु अद्य सम्यक् खादितुमिच्छामः, केवलं शाकानि न पर्याप्तानि। उपहारगृहम् आगत्य को वा शाकानि खादति? आम् सत्यं, मम तु बहु बुभुक्षा अस्ति। मम कृते नूडल्स् आवश्यकम्। मम कृते केसरीबात् आनयतु। मम कृते मसाला दोसा। मम कृते इड्ली साम्बार्। मम कृते ऐस् क्रीम्। परन्तु दिस् कैण्ड् आफ् फुड् आरोग्यस्य हानिर्भवति। आरोग्यमेव महाभाग्यम्। अहं तु शाकानि एव खादामि। किमपि वा करोतु। स्वीकरोतु शाकानि।